नमो वेंकटेशाय। आध्यात्मिक विशेषाणां कृते स्वागतम्। आदौ प्रधानांशाः। भक्तानाम् आनुकूल्यार्थं गूडूरुनगरे ई-दर्शन केन्द्रस्य आरम्भः। तिरुमल तिरुपति देवस्थानस्य अध्यक्षेण कृष्णमूर्ति महाभागेन शुभारम्भः। अद्यैव श्री कल्याण वेंकटेश्वर स्वामिने पुष्पयागः। श्रीनिवास मंगापुरे अंकुरार्पणांगतया सेनापत्युत्सवः। ग्रीष्मकाले सम्मर्द निर्वहणे विशेष श्रद्धा। सामान्य भक्तेभ्यः तिरुमल क्षेत्रे प्रथम प्राधान्यता। तिरुमल क्षेत्रं प्रति आगन्तुम् इच्छुकाः भक्ताः पूर्वयोजनां कृत्वा यथा आगन्तुं शक्नुवन्ति तथा तिरुमल तिरुपति देवस्थानद्वारा ई-दर्शनकेन्द्रैः चीटिका वितरण कार्यक्रमः आरब्धः वर्तते। एतावत् पर्यन्तं 86 ई-दर्शनकेन्द्राणि देशे वर्तन्ते। अस्मिन्नेव सन्दर्भे नेल्लूरु जनपदस्य गूडूरुनगरे अपि ई-दर्शनकेन्द्रस्य आरम्भं तिरुमल तिरुपति देवस्थानस्य धर्मकर्तृमण्डल्याः अध्यक्षः डॉक्टर चदलवाड कृष्णमूर्तिवर्यः शनिवासरे अकरोत्। ई-दर्शनकेन्द्रेषु 6 दिनेभ्यः पूर्वम् आर्जितसेवाचीटिकानाम् आरक्षणं कर्तुं शक्नुवन्ति। रैलयानानां यातायातस्य प्रधानकेन्द्रत्वेन विद्यमाने गूडूरुनगरे अस्य केन्द्रस्य आरम्भेन भक्ताः सन्तुष्टाः वर्तन्ते। तिरुमल तिरुपति देवस्थानस्य अधीने विद्यमाने श्रीनिवासमंगापुरस्य श्री कल्याण वेंकटेश्वर स्वामिनः आलये पुष्पयाग महोत्सवस्य अंकुरार्पण कार्यक्रमः यथाविधि शनिवासरे प्रारब्धः। फेब्रुवरी मासस्य 27 दिनाङ्कतः मार्च 6 दिनाङ्कपर्यन्तम् अत्र कल्याण वेंकटेश्वर स्वामिनः ब्रह्मोत्सवः महता वैभवेन प्रवृत्तः। अस्मिन्नेव सन्दर्भे भानुवासरे मध्याह्ने 2:30तः सायङ्काले 5:00 कल्याण वेंकटेश्वर स्वामिनः पुष्पयागं महता वैभवेन निर्वर्तयिष्यन्ति। एतदङ्गतया शनिवासरे सायङ्काले सेनाधिपत्योत्सवं महता वैभवेन निर्वर्तितवन्तः। तिरुमल क्षेत्रे ग्रीष्म विराम संदर्भे अधिक संख्याकाः भक्ताः भगवद् दर्शनं प्राप्नुवन्ति। अस्मिन् संदर्भे महान् सम्मर्दः अपि भवति। एप्रिल 15 दिनाङ्कतः जून मासान्तं यावत् अधिक संख्याकाः भक्ताः भगवद् दर्शनं प्रतिवर्षं समायान्ति। एतत् मनसि निधाय मासद्वयतः पूर्वमेव तिरुमल तिरुपति देवस्थानस्य ईओ डॉक्टर सांबशिवराव वर्यः अधिकारिभिः सह एतस्य सिद्धता विषये विविध समीक्षा समावेशानां निर्वहणम् अकरोत्। ग्रीष्म विराम संदर्भे तिरुमल क्षेत्रे अत्यधिक भक्ताः भगवद् दर्शनार्थं समायान्ति। आगतेभ्यः भक्तेभ्यः सुलभतया भगवतः दर्शनं प्रापयितुं तथैव आवासादि व्यवस्थां परिकल्पयितुं तिरुमल तिरुपति देवस्थानद्वारा निरन्तर प्रयासः क्रियमाणः वर्तते। अस्मिन् सन्दर्भे तिरुमल तिरुपति देवस्थानस्य कार्यनिर्वहणाधिकारी डॉक्टर सांबशिवराव वर्यः अस्मिन् विषये अधिकारिभिः सह बहुवारं समीक्षा समावेशम् अकरोत्। पूर्व समीक्षा समावेशेषु कृतानां निर्णयानां विषये समीक्षणं तथैव आगामि विषयेषु अपि चर्चा अत्र प्रवृत्ता भवति। अस्मिन् सन्दर्भे ग्रीष्म विरामेषु अधिकसंख्याकाः भक्ताः यथा ग्रीष्मबाधां नानुभवन्ति तथा सर्वेभ्यः सर्वत्र वितानादीनां निर्माणकार्यक्रमः प्रचलति। एतेषु स्थानेषु भक्ताः विश्रान्तिं प्राप्तुं शक्नुवन्ति। तथैव भगवतः दर्शनविषये अपि तिरुमल तिरुपति देवस्थानद्वारा प्रधाननिर्णयाः स्वीकृताः वर्तन्ते। प्रतिशुक्रवासरं भगवतः अभिषेकसेवा महता वैभवेन प्रवर्तते। अभिषेकात् परं विशेषभक्तानां भगवद्दर्शनव्यवस्था परिकल्प्यते। ततः परं 10:00 वृद्धानां तथैव विकलाङ्गानां च दर्शनभाग्यस्य व्यवस्था परिकल्पिता भवति। ततः परं कल्याणोत्सवभक्ताः भगवद्दर्शनार्थम् अनुमन्यन्ते। एतैः कारणैः प्रति शुक्रवासरं सामान्य भक्ताः बहुविलम्बेन भगवतः दर्शनं प्राप्तुं शक्नुवन्ति। एतन्मनसि निधाय शुक्रवासरे इतः परं सर्वदर्शनस्य आरम्भः शीघ्रमेव भविष्यति। शुक्रवासरे अत्यन्त प्रधानानां
अतिथीनाम् एव भगवद्दर्शनव्यवस्था भविष्यति। तथैव दशवादनस्य वृद्धानां तथैव विकलाङ्गानां भगवद्दर्शनव्यवस्था निरस्ता वर्तते। ग्रीष्मकालस्य समाप्तिपर्यन्तम् अपि प्रतिशुक्रवासरं प्रातःकाले वृद्धानां तथैव विकलाङ्गानां दर्शनव्यवस्था न भविष्यति। मध्याह्ने 3 भगवद्दर्शनस्य अवकाशः परिकल्प्यते। ग्रीष्मविरामेषु अधिकसंख्याकाः भगवत्सेवकाः भक्तानां सेवार्थं नियुक्ताः भविष्यन्ति इति अस्मिन् सन्दर्भे अवोचन्। अहोबिलमठस्य पीठाधिपतिनः श्रीमन्तः शठगोप श्रीरङ्गनाथ यतीन्द्र महादेशिकन् महाभागाः शनिवासरे तिरुपतिस्थ गोविन्दराजस्वामिनः आलये भगवद्दर्शनम् अवाप्नुवन्। तथैव उपालयानामपि सन्दर्शनम् अकुर्वन्। आलयस्य समीपे विद्यमाने अहोबिलमठे प्रतिनिधयः स्वागतं व्याहृतवन्तः। दर्शनात् परम् अहोबिलमठे विशेषपूजादिकार्यक्रमाः आयोजिताः आसन्। अस्मिन्नेव सन्दर्भे भक्तेभ्यः आशीर्वचनप्रदानम् अकुर्वन्। तिरुपतिस्थ श्री कोदण्डरामस्वामिनः आलये शनिवासरे सायंकाले भगवतः आन्दोलिका सेवा रमणीयतया प्रवृत्ता। सीतालक्ष्मणसहितः श्रीरामचन्द्रः पुरवीथिकासु विहरन् भक्तेभ्यः मङ्गलमयं दर्शनम् अददात्। अस्मिन् सन्दर्भे भक्ताः सर्वेपि कर्पूरमङ्गलनीराजनं समर्पितवन्तः। आंध्रप्रदेशस्य अनन्तपुरजनपदे विद्यमाने कदिरी श्री लक्ष्मी नरसिंहस्वामिनः आलये पुष्पयागमहोत्सवः यथाविधि प्रवृत्तः। श्रीदेवी भूदेवी सहितः लक्ष्मी नरसिंहः रमणीयतया अलङ्कृत्य मण्डपे उपावेशितः। षोडशोपचारपूजादिकं समर्पितवन्तः। ततः परं विविधपुष्पैः भगवतः अर्चनां कृतवन्तः। भाग्यनगरस्य विविधदेवालयेषु विशेषपूजादिकार्यक्रमाः आयोजिताः आसन्। विविधस्थानेषु प्रवृत्तानां कार्यक्रमाणां समाहारः अत्र विद्यते। भाग्यनगरस्य चन्दानगरे विद्यमाने श्री वेङ्कटेश्वरस्वामिनः आलये शनिवासरे कल्याणोत्सवं नेत्ररञ्जकतया निर्वर्तितवन्तः। कल्याणवेदिकायां यज्ञोपवीतधारणादिप्रक्रियाभिः कल्याणोत्सवम् आकर्षकतया निरवहन्। भक्ताः भक्तिश्रद्धाभ्याम् अस्मिन् कार्यक्रमे उपस्थिताः आसन्। भाग्यनगरस्य बंजारा हिल्स प्रान्ते विद्यमाने श्री सीतारामाञ्जनेयस्वामिनः आलये श्रीरामनवम्योत्सवः प्रारब्धः। एतदर्थम् आलयस्य सज्जतां कृतवन्तः वर्तन्ते। लक्ष्मणस्य सीतादेव्याः हनुमतश्च रामस्य च रमणीयतया अलङ्कारादिकम् अस्मिन् सन्दर्भे अकुर्वन्। रामनवम्योत्सवदिने अत्र अधिकसंख्याकाः भक्ताः भगवद्दर्शनार्थम् आगमिष्यन्ति। एतदर्थम् अधिकारिणः सर्वविधसिद्धतानां समीक्षणम् अकुर्वन्। आलय प्रांगणे श्री भवानी रामलिंगेश्वर स्वामिनः उपालये अधिकसंख्याकाः भक्ताः भगवद्दर्शनम् अवाप्नुवन्। श्रीनगर कालनी प्रान्ते विद्यमाने श्री वेङ्कटेश्वर स्वामिनः आलये फाल्गुणमासस्य शनिवासरं पुरस्कृत्य विशेषपूजां निर्वर्तितवन्तः। अस्मिन् सन्दर्भे तुलसीदलैः अर्चनाम् अकुर्वन्। भक्ताः सामूहिकतया विष्णुसहस्रनामपारायणम् अकुर्वन्। भाग्यनगरस्य फिल्म नगरे विद्यमाने दैवसन्निधाने शनिवासरे श्री वेङ्कटेश्वर स्वामिने पूजां निर्वर्तितवन्तः। अस्मिन्नेव सन्दर्भे विविधदेवतापूजादिकं च निर्वर्तितवन्तः। फाल्गुणमासस्य सन्दर्भे अस्मिन्नेव प्राङ्गणे सर्वदेवताराधनं कर्तुम् अवकाशः परिकल्पितः आसीत्। विशाखा महानगरस्य श्री वेङ्कटेश्वर स्वामिनः आलये विशेषकार्यक्रमाः आयोजिताः आसन्। रमणीयतमे अस्मिन् आलये सुन्दरतया अत्र फाल्गुनमासोत्सवम् आकर्षकतया निर्वर्तितवन्तः। अस्मिन्नेव सन्दर्भे भगवतः विशेषदर्शनव्यवस्थापि परिकल्पिता आसीत्। भगवन्तं विविधपुष्पैः रमणीयतया अलङ्कृतवन्तः आसन्। तथैव अस्मिन्नेव सन्दर्भे देव्याः दिव्यदर्शनमपि भक्ताः अवाप्नुवन्। महालक्ष्मी अस्मिन् सन्दर्भे धूपदीपादिकं निर्वर्तितवन्तः। तथैव पञ्चमुख आञ्जनेयस्वामिनः आलये अपि अधिकसंख्याकाः भक्ताः भगवद्दर्शनम् अवाप्नुवन्।
कर्नाटकराज्यस्य बळ्ळारिनगरे नवग्रह महारुद्रयागं निर्वर्तितवन्तः। लोककल्याणार्थम् अयं यागः आयोजितः आसीत्। विविधस्थानेभ्यः आगताः भक्ताः यागकार्यक्रमे भागम् अगृह्णन्। अस्मिन् सन्दर्भे विविधद्रव्याणां समर्पणं तथैव रुद्रपारायणादिकं च कृतवन्तः। चित्तूरुनगरस्य विविधालयेषु अधिकसंख्याकाः भक्ताः भगवद्दर्शनम् अवाप्नुवन्। संतपेटा प्रान्ते विद्यमाने श्री दुर्गाम्बा देवालये तथैव इरुवारं स्वर्णभैरवी आलये च विशेषकार्यक्रमाः कुङ्कुमार्चनादिकार्यक्रमाश्च आयोजिताः आसन्। आलयप्राङ्गणे भक्ताः पङ्क्तिषु उपविश्य कुङ्कुमार्चनाकार्यक्रमे भागग्राहिणः आसन्। तथैव चिदम्बरेश्वरदेवालये नन्दिवाहनसेवा रमणीयतया प्रवृत्ता। अस्मिन् सन्दर्भे भक्ताः नवग्रहमण्डपे दीपज्वालनं कृत्वा प्रदक्षिणम् अकुर्वन्। सिकंदराबाद नगरस्य सर्वदेवता मंदिरे 18तम वार्षिकोत्सव कार्यक्रमः आयोजितः आसीत्। अस्मिन् सन्दर्भे यागशालायां सकलदेवताराधनं, रुद्राभिषेकं, कुङ्कुमार्चनादि कार्यक्रमं च निर्वर्तितवन्तः। अस्मिन् कार्यक्रमे अधिकसंख्याकाः भक्ताः आगताः आसन्। अस्मिन्नेव सन्दर्भे भक्ताः सामूहिकतया विष्णुसहस्रनाम्नां तथैव ललितासहस्रनाम्नां च पारायणम् अकुर्वन्। करींनगर जनपदस्य कोरुट्ला ग्रामे श्री शिव मार्कण्डेय कोटि नवदुर्ग देवालयस्य वार्षिकोत्सवः महता वैभवेन प्रवर्तते। अस्मिन् कार्यक्रमे हम्पी पीठस्य श्री शंकराचार्य विद्यारण्य भारती स्वामिपादाः उपस्थिताः आसन्। पुरवीथिकासु महता वैभवेन स्वागत कार्यक्रमः आयोजितः आसीत्। अस्मिन्नेव सन्दर्भे पीठाधिपति महाभागाः यागशालायां प्रवृत्ते चतुर्वेद पारायणे, रुद्रपारायणे, देवीत्रय सूक्त पारायणे च उपस्थिताः आसन्। ततः परं भक्तान् उद्दिश्य अनुग्रहभाषणमपि अकुर्वन्। मेदक् जनपदस्य मक्कराजुपेटा ग्रामे विद्यमाने शिवालये नूतन विग्रह प्रतिष्ठापनम् अकुर्वन्। नूतन विग्रहान् आलय समीपे संस्थाप्य रमणीयतया उत्सवं निर्वर्तितवन्तः। ततः परं यागशालायां गणपतिपूजां, कलशस्थापनं, पञ्चगव्याधिवासम्, अखण्ड दीपाराधनम्, अंकुरार्पणं च अस्मिन् सन्दर्भे यथाविधि अकुर्वन्। श्रीशैल महाक्षेत्रस्य समीपे विद्यमाने दोर्नाल मार्गे श्री नल्लमल्ल अभयाञ्जनेय स्वामिनः आलयस्य शिखर यंत्र ध्वज प्रतिष्ठापनादि कार्यक्रमाः प्रवृत्ताः। पुरातनस्य अस्य आलयस्य जीर्णोद्धरणम् अस्मिन्नेव सन्दर्भे अत्रत्य भक्ताः अकुर्वन्। अस्मिन् सन्दर्भे मूलमूर्तिं विशेषतया पूजितवन्तः। यागशालायां विविध आगमोक्त कार्यक्रमाः प्रवृत्ताः। ध्वजस्तंभ प्रतिष्ठापनादि कार्यक्रमाश्च अस्मिन् सन्दर्भे अभवन्। चित्तूरु जनपदस्य पलमनेरु समीपे विद्यमाने कूर्मयी ग्रामे श्री दण्डु मार्यम्मादेव्याः आलये विशेष पूजादि कार्यक्रमाः प्रवृत्ताः। अस्मिन् सन्दर्भे आलयं विद्युद्दीपैः रमणीयतया अलङ्कृतवन्तः आसन्। अस्मिन्नेव सन्दर्भे देवीं विविधपुष्पैः अलङ्कृत्य अष्टोत्तरशत नाम पारायणपूर्वकं कुङ्कुमार्चनां निर्वर्तितवन्तः। तथैव मङ्गलनीराजनादि कार्यक्रमाः प्रवृत्ताः। अस्मिन् कार्यक्रमे भक्ताः स्वोत्साहं भागम् अगृह्णन्।
तमिळ्नाडुराज्यस्य विविधस्थानेषु प्रवृत्तानां विशेषोत्सवानां विषये इदानीं जानीमः। आलयानां नगरत्वेन सुप्रसिद्धे काञ्चीपुरे विद्यमाने श्री कोमलवल्ली सहित यथोक्तकारी पेरुमाळ् आलये फाल्गुणब्रह्मोत्सवः प्रवर्तते। अस्मिन् सन्दर्भे भगवन्तं रमणीयतया अलङ्कृतवन्तः आसन्। तथैव सूर्यप्रभावाहनसेवां भगवते पुरवीथिकासु निर्वर्तितवन्तः। भक्ताः कर्पूरमङ्गलनीराजनेन भगवन्तं स्वागतीकृतवन्तः। तमिळ्नाडुराज्यस्य ईरोड् जनपदस्य भवानी समीपे विद्यमाने श्री भद्रकालीदेव्याः आलये दीपोत्सवः रमणीयतया प्रवृत्तः। लोकशान्त्यर्थम् अत्र दीपोत्सवः आयोजितः आसीत्। अस्मिन् सन्दर्भे आलयप्राङ्गणे भक्ताः दीपज्वालनेन भगवतः देव्याः दिव्य आशीर्वचनं प्राप्तवन्तः। तमिळ्नाडुराज्यस्य मन्नार्गुडि प्रान्ते विद्यमाने नागपट्टणस्य श्री सौन्दरराजपेरुमाळ् आलये भगवतः रथोत्सवः वैभवेन प्रवृत्तः। अष्टोत्तरशत श्रीवैष्णवदिव्यदेशेषु अन्यतमे अस्मिन् आलये फाल्गुणब्रह्मोत्सवः महता वैभवेन प्रवृत्तः। अस्मिन् सन्दर्भे सौन्दरराजपेरुमाळ् देवं रमणीयतया सुवर्णाभरणैः अलङ्कृत्य रथस्योपरि उपावेशितवन्तः। ततः परं विविधवाद्यपुरस्सरं पुरवीथिकासु रथोत्सवम् आकर्षकतया निर्वर्तितवन्तः। तिरुमलक्षेत्रस्य नादनीराजनवेदिकायां शनिवासरे कूचिपुडी नृत्यप्रदर्शनकार्यक्रमः रमणीयतया अभवत्। चेन्नैनगरस्य कलैमामणि शैलजा स्वस्य बृन्देन रमणीयतया नृत्यप्रदर्शनम् अकरोत्। आध्यात्मिक विशेषाः एतावता समाप्ताः। पुनः अद्य मध्याह्ने प्रसार्यमाणे तेलुगुभाषायाः आध्यात्मिकविशेषे पुनर्मिलामः। ओं नमो वेङ्कटेशाय।